நவராத்திரி 9 நாள் பாராயணம். 2ஆம் நாள் பாராயணம். அத மத்தியமச்சரித்திரம் न्यासः ओम अस्य मध्यमचरित्रस्य विष्णुऋषिः उष्णिच्छन्दः महालक्ष्मीर्देवता शाकम्भरी शक्तिः दुर्गा बीजं वायुस्तत्त्वं यजुर्वेदस्वरूपं श्रीमहालक्ष्मीप्रीत्यर्थे जपे विनियोगः महालक्ष्मीध्यानम् ओम अक्षस्रत्परसुं गतेषु कुलिसं पद्मं तनुकुण्डिकां दण्डं शक्तिं असिञ्च सर्मजलजं कण्डां सुराभाजनं शूलं पाससुदर्शने च ददतीं हस्ते प्रबालप्रभां सेवे सौरिभमर्दिनीमिह महालक्ष्मीं सरोजस्थिताम्। द्वितीयोऽध्यायः महिषासुरसैन्यवधः। ओं ह्रीं ऋषिरुवाच देवासुरमभूद्युद्धं पूर्णमब्धशतं पुरा महिषेऽसुराणामतिभे देवानां च पुरन्दरे तत्रासुरैर्महावीर्यैर्देवसैन्यं पराजितं जित्वा च सकलान् देवानिन्द्रो भून्महिषासुरः ततः पराजिता देवा पद्मयोनिं प्रजापतिं पुरस्कृत्य गतास्तत्र गत्रे च गरुडध्वजौ यथा वृत्तं तयोस्तत्त्वन्महिषासुरसेष्टितं त्रिदशा गतयामासुर्देवाभिभवविस्तरं सूर्येन्द्रग्राननिलेन्दूनां यमस्य वरुणस्य च अन्येषाञ्चाधिकाराञ्च स्वयमेवातिष्ठति स्वर्गान् निराकृताः सर्वे धेन देवगणा भुवि विचरन्ति यदा मर्द्या महिषेण दुरात्मना एतत्त्वकथितं सर्वम् अमरारिविचेष्टितं चरणं वप्रपन्ना स्मो वतस्तस्य विचिन्त्यताम् इत्थं निशम्य देवानां वचांसि मधुसूदनः शकारकोपं सम्पुच्छ भ्रुकुटिकुटिलाननौ तदाधिकोपपूर्णस्य चक्रिणो वदनात् ततः निश्चक्राममहत्तेजो ब्रह्मणः शङ्करस्य च अन्येषां चैव देवानां चक्रादीनां शरीरतः निर्गतं सुमहत्तेजस्तच्चैक्यं समगच्छत अतीव तेजसकूटं ज्वलन्तमिव पर्वतं तदृशुस्ते सुरास्तत्र ज्वालाव्याप्तदिगन्तरम् अतुलं तत्र तत्तेजः सर्वदेव शरीरजम् एकस्तं तदभून्नारी व्याप्तलोकत्रयं द्विषा यतभूच्छाम्भवं तेजस्तेना जायत तन्मुखं यां येन चापवन् केशा बाहवो विष्णुतेजसा सौम्येन स्तनयोर्युग्मं मत्यं चैन्द्रेण चाभवत् वारुणेन स झङ्गोरुनितम्बस्तेजसा भुवः ब्रह्मणस्तेजसा पादौ तदङ्गुल्योद्गतेजसा वसूनां च कराङ्गुल्यः कौबेरेण च नासिका तस्यास्तु दन्ताः सम्भूता प्रजापत्येन तेजसा नयनत्रिदयं जज्ञे तथा भागवतेजसा भ्रुवौ च सञ्जयोस्तेजश्रवणावनिलस्य च अन्येषां चैव देवानां सम्भवस्तेजसां शिवा ततः समस्तदेवानां तेजो राशि समुद्भवां तां विलोक्य मुदं प्राभुरमरा महिषार्तिताः शूलं शूलात् विनिष्कृष्य तदौ तस्यै पिनाकदृक् चक्रं च दत्तवान् कृष्णः समुद्बात्य स्वचक्रतः शङ्खं च वरुणः शक्तिं तदौ तस्यै हुताशन मारुतो दत्तवां शापं बाणपूर्णेषु तदेर्दुषि वज्रमिन्द्रसमुद्बाद्य कुलिसा तमराधिपः तदौ तस्यै सहस्राक्षो घण्टामैरावताद्गजात् कालदण्डात्यमोदण्डं पासं चाम्बुपतिर्ततौ प्रजापतिसाक्षमालां तदौ ब्रह्माकमण्डलुं समस्तरोमकूपेषु निजरश्मीन् दिवाकरः कालच्च दत्तवान् खड्गं तस्यात् शर्म च निर्मलं क्षीरोदच्चामलं हारमजरे च तताम्बरे चूडामणिं तथा दिव्यं कुण्डले कटकानि च अर्धचन्द्रं तथा शुभ्रं केयूरान् सर्वबाहुषु नूपुरौ विमलौ तद्वद्ग्रैवेयकमनुत्तमम् अङ्गुलीयकरत्नानि समस्ता स्वङ्गुलीषु च विश्वकर्मा तदौ तस्यै परशुञ्चादिनिर्मलम् अस्त्राण्यनेकरूपाणि तदाप्येत्यञ्चदंशनम् अम्लानपङ्कजां मालां शिरसि चापराम् अददज्जलधिस्तस्यै पङ्कजं चातिशोभनम् हिमवान् वाहनं सिंहं रत्नानि विवितानि च तदा वसून्यं सुरया पानपात्रं धनाधिपः शेषच्च सर्वनागेश महामणिविभूषितं नागहारं तदौ तस्यै तत्येयः पृथिवीमिमाम् अन्यैरभिसुरैर्देवी भूषणैरायुधैस्तथा सम्मानिता नानादोच्चैः साट्टः असम्मुहुर्मुहुः तस्यानादेन घोरेण कृष्णमाभूरितं नपः अमायदातिमहता प्रतिशब्दो महानभूत् सुक्षुभुः सकला लोका समुद्राच्च सकम्बिरे
చశాలవసుదాచేలు సకలాచ్చ మహీతరాః జయేతి దేవాచ్చ ముదా దామూసు సింహవాహిని తుష్టూర్మునయచ్చైనాం భక్తి నమ్రాత్మమూర్తయః దృష్ట్వా సమస్తం సంక్షుబ్ధం త్రైలోక్యమమరారయః సన్నత్తాకిల సైన్యాస్తే సముత్తస్దురుతాయుతాః ఆక్కిమేదతి తిక్రోతా దాపాశ్య మహిషాసురః అభ్యదావత సంశబ్దమశేషైరసురైర్వృతః స దదర్శ తతో దేవీం వ్యాప్తలోకత్రయాం దిశా పాదాగ్రాంత్యానదభువం కిరీటోల్లిఖితాంబరాం శోభితాశేషపాదాలాం తనుర్జా నిస్వనేన తాం నిశోభుజ సహస్రేణ సమంతాత్ వ్యాప్త సంస్థితాం తతః ప్రవవృతే యుద్ధం దయా దేవ్యాసురద్విషాం శస్త్రాస్త్రైర్బహుతా ముక్తైరాతిభీత దిగంధరం మహిషాసురసేనాని చిక్షురాఖ్యో మహాసురః యూతే సమరచ్చాన్యై చతురంగఫలాన్వితః రథానామయుధైషడ్భిరుదక్రాగ్యో మహాసురః అయుధ్యదాయుతానాం చ సహస్రేణ మహాహనుః పంచాశద్భిశ్చ నియుధైరసిలో మా మహాసురః అయుతానాం సదేశద్భిర్బాష్కలో యుయుతే రణే గజవాజీ సహస్రౌకైరనేకైః పరివారితః వృతో రథానాం కోట్యా చ యుద్ధే తస్మిన్న యుధ్యత పిటాలాఖ్యో యుధానాంచ పంచాశద్భిరథాయుతైః యుతే సంయుగే తత్ర రథానాం పరివారితః అన్యే చ తత్రాయుతసో రథనాగహయైర్వృతాః యుదుః సంయుగే దేవ్యా సగ తత్ర మహాసురాः కోటికోటిసహస్రైస్తు రథానాం దందినాం తథా హయానాం చ వృతో యుద్ధే తత్రాభూన్మహిషాసురः తోమరైర్బిందిపాలైశ్చ శక్తిభిర్ముసలైస్తథా యుతుః సంయుగే దేవ్యా ఖడ్గైః పరశుపట్టిశైః కేషిచ్చ శిక్షుభుः శక్తి కేషిత్పాశాంస్తథా పరే ఏవీం ఖడ్గప్రహారైస్తు ते तां हन्तुं प्रचक्रमुः सापि देवी ततस्तानि शस्त्राण्यस्त्राणि चण्डिका लीलयैव प्रचिच्छेद निजशस्त्रास्त्रवर्षिणी अनायस्तानना देवी स्तूयमानासुरर्षिभिः मुमोचासुरदेहेषु शस्त्राण्यस्त्राणि शेश्वरी सोऽभिकृतो दुतसटो देव्या वाहनकेसरी सचारासुरसैन्येषु वनेष्विव हुताशनः निःश्वासान्मुमुसेयां च युद्धमाना रणेऽम्बिका त एव सत्यसम्भूता गणाः शतसहस्रचः युतुस्ते परशुभिर्बिन्दिपालासि भट्टशैः नाशयन्तो सुरगणां देवी शक्तिबभृंहिताः अवादयन्त पटहान् गणाः शङ्कास्तथा परे मृदङ्गां च तदैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः खड्गादिभिश्च सदशो निजगानमहासुरान् पादयामास चैवान्यान् घण्टास्वनविमोहितान् असुरान् भुविभाषेण बद्ध्वा चान्यानघर्षयत् केचिद्युताकृतास्तीक्ष्णैः खड्गपातैस्तदा परे विबोधिता निपातेन गदया भुवि चेरते वेमुच्च केचित् रुधिरं मुसलेन भृसंहताः केचिन्निपतिता भूमौ भिन्नात् शूलेन वक्षसि निरन्तरा च रोगेण कृता केचित्रनाजिरे शल्यानुकारिणः प्राणान् मुमुसुस्त्रिदशार्तनाः केषाञ्चिद्बाहवच्छिन्नाच्छिन्नग्रीवास्तथा परे चिरांसि पेतुरन्येषामन्ये मध्ये विदारिताः विच्छिन्नजङ्गास्त्वपरे पेतुरुर्व्या महासुराः एकबाह्वक्षिशरणा केचिद्देव्याद्युताकृताः छिन्नेश्चाभिचन्ये शिरसि पतिता पुनरुद्धिताः गपन्तायुतिर्देव्या गृहीत परमायुधाः ननृदुच्चापरे तत्र युद्धे तूर्यलयाश्रिताः गपन्दाश्चिन्न शिरस खड्गशक्तिष्टिबाणयः दिष्टदिष्टेति भाषन्तो देवी मन्ये महासुराः पातितेरदनागाश्वैरसुरैश्च वसुन्धरा अगम्यासापवत्तत्र यत्राभूत् समहारणः शोणितौका महानत्य तत्यस्तत्र प्रशुश्रुवुः मध्ये चासुरसैन्यश्च वारणासुरवाजिनाम् क्षणेन तन्महासैन्यमसुराणां तदाम्बिका निन्ये क्षयं यदा वह्निस्दृणतारुमहाशयं स च सिंहो महानादमुत्सृजन् दुदकेसरः शरीरेभ्यो मरारीणाम् असूनिव विचिन्वति देव्या गणैश्च दैस्तत्र कृतं युद्धं महासुरैः यदेषां दुदुशुर्देवा पुष्पवृष्टिमुषोदिभिः ओम जय जय श्री मार्कंडेय पुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये द्वितीयोऽध्यायः।
ஓம் ஹ்ரீம் சாங்காயை சாயுதாயை சசக்திகாயை சபரிவாராயை சவாகனாயை ஸ்ரீ மகாலட்சுமை அஷ்டாவிம்சதிவர்ணாத்மிகாயை லக்ஷ்மி பீஜாதிஷ்டாதிரியை மகாகுதிம் சமர்ப்பயாமி. நமஸ்வாகா. நவராத்திரி 9 நாள் பாராயணம். 2ஆம் நாள் பாராயணம். 3வது அத்தியாயம் மகிஷாசுரவதம். திருத்தீயோத்யாயः மகிஷாசுரவதः. தியானம். ஓம் உத்யத்பானுசகஸ்ரகாந்திமருணக்ஷௌமாம் சிரோமாலிகாம் ரக்தாலிப்தபயோதராं ஜபவटीं வித்யாமபீதிं வரம் ஹஸ்தாப்ஜைர்தததீं त्रिनेत्रविलसद्वक्त्रारविन्दश्रियं देवीं भक्तिहिमांसुरत्नमुकुटां वन्दे रविन्दस्थिताम्. ஓம் ऋषिरुवाच निगन्यमानं तैत्सैन्यम् अवलोक्य महासुरः सेनानीत्सिक्षुरकोपाद्ययोत्तमदाम्बिकां स देवीं सरवर्षेण ववर्ष समरे सुरः यदा मेरुगिरे शृङ्गं द्वयवर्षेण धोयतः तस्य चित्वा ततो देवी लीलयैव चरोत्करान् जगानतुरकान् बाणैर्यद्दारन् चैव वाजिनां चिच्छेद च धनुः सत्यो ध्वजं चादिसमुश्रितं दिव्यादशैव गात्रेषु छिन्नधन्वानमासुकैः सच्चिन्नद्धन्वा विरतो हताशो हतसारथिः अभ्यधावत तां देवीं खड्गचर्मधरोऽसुरः सिंहमागत्य खड्गेन तीक्ष्णधारेण मूर्धनि आजकानभुजे सव्ये देवीमप्यतिवेगवान् तस्याः खड्गो भुजं प्राप्य पपाल नृपनन्दन ततो जग्राकचूलं स कोपातरुणलोचनः शिक्षेप च ततस्तत्तु भद्रकाल्यां महासुरः झाज्वल्यमानं तेजोभिरविबिम्बमिवाम्बरात् दृष्ट्वा तदा पदच्छूलं देवी शूलममुञ्चत तत्शूलं च तदा धेन नीतं स च महासुरः हते तस्मिन् महावीर्ये महिषस्य समूपतौ आजकामगजारूढचामरस्त्रिदशार्दनः सोऽपि शक्तिं मुमोचाद देव्यास्तामम्बिकाधृतं ह्रूङ्काराभिगतं भूमौ पादयामास निष्प्रभां भग्नां शक्तिं निपतितां दृष्ट्वा क्रोधसमन्वितः शिक्षेप चामरशूलं बाणैस्तदपि साक्षिणत् ततः सिंहसमुत्पद्य गजकुम्भान्तरे स्थितः बाहुयुद्धेन युते देनाच्चे स्थितशारिणा युध्यमानो तदस्तौ तु तस्मान्नाहान् महीं गतौ युधातेति सम्प्रतौ प्रहारैरतिदारुणैः ततो वेगाद्यमुत्पद्य निबत्य च मुरारिणा करप्रहारेण शिरश्चामरस्य पृथक् कृतम् उदग्रचरणे देव्या शिलावृक्षादिभिर्हतः दन्तमुष्टिदलच्छैव करालच्छ निपातितः देवी कृत्तागता पादैः शूर्णयामाच चोद्धतं बाष्कलं बिन्दिपालेन पाणैस्ताम्रं तदान्तकम् उग्रास्य मुक्रवीर्यं च तदैव च महाहनुं त्रिनेत्रा च त्रिशूलेन जगान परमेश्वरी पिटालस्यासि नाखायात् पादयामास वैश्चिरः दुर्धरं दुर्मुखं शोभौ शरैर्निन्येयमक्षयम् एवं संक्षीयमाणे तु स्वसैन्ये महिषासुरः माहिषेण स्वरूपेण त्रासयामास तान् गणान् काञ्चित् तुण्डप्रहारेण कुरक्षेपैस्तथा परान् लाङ्गूलताडितां चान्यान् शृङ्गाभ्यां च विधारितान् वेगेन काञ्चिदपरान् नादेन भ्रमणेन च निःश्वासभवनेनान्यान् पादयामास भूतले निपाद्य प्रमदानीकमभ्यधावतसोऽसुरः सिंहं हन्तुं महादेव्या कोपं चक्रे तदोऽम्बिका सोऽपि कोपान् महावीर्य कुरक्षुण्णमहीतलः शृङ्गाभ्यां पर्वतानुच्चां चिक्षेप च ननाद च वेगभ्रमण विक्षुण्णा महीतस्य व्यशीर्यत लाङ्कूलेनाहतशाब्दी प्लावयामास सर्वतः नुतशृङ्गविपिन्नाच्च घण्टं घण्टं युयुर्कणाः श्वासानिलास्ता सदसो निवेतुर्नभसोचलाः इति क्रोधसमात्मादमापदन्तं महासुरं दृष्ट्वा सा चण्डिका कोपं तत्त्वदाय तदा करोत् साक्षित्वा तस्य वैपासं तम्पबन्धं महासुरं दद्याजमागिषं रूपं सोऽपि बद्धो महामृते ततः सिंहो भवत्सन्यो यावत् तस्याम्बिका शिरः छिनत्तिदावत् पुरुषः खड्गपाणिरदृश्यत तत एवासु पुरुषं देवी चिच्छेदसायकैः तं खड्गचर्मणा सार्धं ततः सोऽभून्महागजः करेण च महासिंहं तं शकर्ष जगर्ज च कर्षतस्तु करं देवी खड्गेन निरकृन्दत
ततो महासुरो भूयो मागिशं वपुरा स्थितः तदैव क्षोभयामास त्रैलोक्यं यशचाराचरं ततः कृत्ता जगन्माता चण्डिका पानमुत्तमं पबौ पुनः पुनश्चैव जघासारुणलोचना ननर्दचासुरस्सोऽपि बलवीर्यमदोद्धतः विषाणाभ्यां च शिक्षेप चण्डिकां प्रतिभूतरान् सा च तान् प्रगितांस्तेन चूर्णयन्ती चरोत्करैः उवाच तं मदोद्धूतं मुगरागाकुलाक्षरं देव्युवाच गर्ज गर्ज क्षणं मूढ मधु यावत् पिबाम्यहं मया त्वयि हतेऽत्रैव गर्जयिन्त्यासु देवताः ऋषिरुवाच एवमुक्त्वा समुद्गत्य सारूढा तं महासुरं पादेनाग्रम्य कण्ठे च शूलेनैनमताटयत् सतोऽसोऽपि पदाग्रान्तास्तदा निजमुखात् ततः अर्धनिष्क्रान्त एवासीत् देव्या वीर्येण संवृतः अर्धनिष्क्रान्त एवासौ युध्यमानो महासुरः तया महासिना देव्या क्षिरच्छित्वा निपातितः हतो कृतं सर्वं दैत्यसैन्यं ननाच तत् प्रहर्षञ्च परं जग्मुः सकला देवतागणाः तुष्टुवुस्तां सुरा देवीं सह दिव्यैर्महर्षिभिः जगुर्गन्धर्वपतयो ननृदुच्चाप्सरो गणा। ओम जय जय श्री मार्कंडेय पुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये तृतीयोऽध्यायः। ओम जयन्ती साङ्कायै सायुधायै सशक्तिकायै सपरिवारायै सवाहनायै लक्ष्मीबीजाधिष्ठाद्र्यै महाहुतिं समर्पयामि नमः स्वाहा।